तीक्ष्णदंष्ट्र कालभैरवाष्टकम्। यं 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 यक्षरूपं दशदिशि विदितं भूमिकम्पायमानं सं सं संहारमूर्तिं शिरमकुटजटाशेखरं चन्द्रबिम्बं दं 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 दीर्घकायं विकृतनखमुखं चोर्ध्वरोमं कराळं पं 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 पापनाशं प्रणमत सततं भैरवं क्षेत्रपालम्। रं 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 रक्तवर्णं कटिकटिततनुं तीक्ष्णदंशाकराळं घं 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 घोष घोष गग गग घटितं गर्जरं घोरनादं कं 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 कालपाशं धृक धृक धृकितं ज्वालितं कामदाहं तं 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 दिव्यदेहं प्रणमत सततं भैरवं क्षेत्रपालं लं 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 वदन्तं लललललितं दीर्घजिह्वाकराळं धूं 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 धूम्रवर्णं स्फुटविकटमुखं भास्करं भीमरूपं रुं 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 रुण्डमालं रवितमनियतं ताम्रनेत्रं कराळं नं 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 नग्नभूषं प्रणमत सततं भैरवं क्षेत्रपालं वं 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 वायुवेगं नत जनसदयं ब्रह्मसारं परन्तं खं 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 खड्गहस्तं त्रिभुवनविलयं भास्करं भीमरूपं चं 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 चलित्वा चल चल चलिताच्चालितं भूमिचक्रम् मं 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 मायिरूपं प्रणमत सततं भैरवं क्षेत्रपालं शं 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 शङ्खहस्तं शशिकरधवलं मोक्षसम्पूर्णतेजं मं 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 महान्तं कुलमकुलकुलं मन्त्रगुप्तं सुनित्यं यं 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 भूतनाथं किलि किलि किलितं बालकेळीप्रधानम् अं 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 अन्तरिक्षं प्रणमत सततं भैरवं क्षेत्रपालं खं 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 खड्गभेदं विषममृतमयं कालकालं कराळं क्षं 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 क्षिप्रवेगं दह दह दहनं तप्तसन्दीप्यमानं हौं हौं हौङ्कारनादं प्रकटितगहनं गर्जितैर्भूमिकम्पं वं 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 बाललीलं प्रणमत सततं भैरवं क्षेत्रपालं सं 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 सिद्धियोगं सकलगुणमुखं देवदेवं प्रसन्नं पं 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 पद्मनाभं हरिहरमयनं चन्द्रसूर्याग्निनेत्रम् ऐं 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 ऐश्वर्यनाथं सततभयहरं पूर्वदेवस्वरूपं रौं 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 रौद्ररूपं प्रणमत सततं भैरवं क्षेत्रपालम्। हं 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 हंसयानं हसितकलहकं मुक्तयोगाट्टहासम् नं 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 नेत्ररूपं शिरमुकुटजटाबन्धबन्धाग्रहस्तम् टं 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 टङ्कारनादं त्रिदशलटलटं कामगर्वापहारं भुं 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 भूतनाथं प्रणमत सततं भैरवं क्षेत्रपालम्। इत्येवं कामयुक्तं प्रपठति नियतं भैरवस्याष्टकं ये निर्विघ्नं दुःखनाशं सुरभयहरणं ढाकिनी शाकिनीनां नश्येद्दिव्याग्रसर्पौ हुतवतसलिले राज्यशंशस्य शून्यं सर्वा नश्यन्ति दूरं विपद इति भृशं चिन्तनात् सर्वसिद्धिम्। भैरवस्याष्टकमिदं षाण्मासं यः पठेन्नरः स याति परमं स्थानं यत्र देवो महेश्वरः। सिन्दूरारुणगात्रं च सर्वजन्मविनिर्मितं मुकुटाग्र्यधरं देवं भैरवं प्रणमाम्यहम्। नमो भूतनाथं नमो प्रेतनाथं नमः कालकालं नमः रुद्रमालं नमः कालिका प्रेमलोलं करालं नमो भैरवं काशिकाक्षेत्रपालम्। इति तीक्ष्णदंष्ट्रकालभैरवाष्टकम्।